ॐ सरस्वत्यै नमः श्रीसरस्वतीस्तोत्रम् या कुन्देन्दुतुषारहारधवळा या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभुदिभिर्देवैः सदा पूजिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापः दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिनिभैरक्षमालां दधाना हस्तेनैकेन ना पद्मं सितमपि च शुकं पुस्तकं चापरेण भासाकुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाणासमाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना सुरासुरैः सेवितपादपङ्कजा करे विराजत्कमनीयपुस्तक पत्नी कमलासनस्थिता सरस्वती नृत्यतु वाचि मे सदा सरस्वती सरसिजकेसरप्रभा कमलासनप्रिया, घनस्तनी कमलविलोललोचना मनस्विनी भवतु वरप्रसादिनी सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा सरस्वती नमस्तुभ्यं सर्वदेवि नमो नमः शान्तरूपे शशिधरे सर्वयोगे नमो नमः नित्यानन्दे निराधारे निष्कलायै नमो नमः विद्याधरे विशालाक्षि शुद्धज्ञाने नमो नमः शुद्धस्फटिकरूपायै सूक्ष्मरूपे नमो नमः शब्दब्रह्मे चतुर्हस्ते सर्वसिद्ध्यै नमो नमः मुक्तालङ्कृतसर्वाङ्ग्यै मूलाधारे नमो नमः मूलमन्त्रस्वरूपायै मूलशक्त्यै नमो नमः मणोन्मणि महायोगे वागीश्वरी नमो नमः वाग्म्यै वरदहस्तायै वरदायै नमो नमः वेदायै वेदरूपायै वेदान्तायै नमो नमः गुणदोषविवर्जिन्यै गुणदीप्त्यै नमो नमः सर्वज्ञाने सदानन्दे सर्वरूपे नमो नमः सम्पन्नायै कुमार्यै च सर्वज्ञेते नमो नमः योगानार्या उमादेव्यै योगानन्दे नमो नमः दिव्यज्ञानत्रिनेत्रायै दिव्यमूर्त्यै नमो नमः अर्धचन्द्रजटाधारी चन्द्रबिम्बे नमो नमः चन्द्रादित्यजटाधारी चन्द्रबिम्बे नमो नमः अनुरूपे महारूपे विश्वरूपे नमो नमः अरिमाद्यष्टसिद्धायै आनन्दायै नमो नमः ज्ञानविज्ञानरूपायै ज्ञानमूर्ते नमो नमः नानाशास्त्रस्वरूपायै नानारूपे नमो नमः पद्मदा पद्मवंशा च पद्मरूपे नमो नमः परमेष्ट्यै परामूर्त्यै नमस्ते पापनाशिनी महादेव्यै महाकाल्यै महालक्ष्म्यै नमो नमः ब्रह्मविष्णुशिवायै च ब्रह्मनार्यै नमो नमः कमलाकरपुष्पा च कामरूपे नमो नमः कपाली कर्मदायै नमो नमः सायं प्रातः पटेन्नित्यं षण्मासात् सिद्धिरुच्यते चोरव्याघ्रभयं नास्ति पठतां शृण्वतामपि इत्थं सरस्वतीस्तोत्रम् अगस्त्यमुनिवाचकं सर्वसिद्धिकरं नृणां सर्वपापप्रणाशनम् इति श्री अगस्त्यमुनिप्रोक्तं श्रीसरस्वतीस्तोत्रम्